इत्यस्ति विशेषः। इदानीं वार्ताः विस्तरेण। प्रधानमंत्री नरेंद्र मोदी अद्य प्रातः 11 वादने दृश्यश्रव्य परान्तर्जालीय माध्यमेन विभिन्नेषु प्राशासनिक विभागेषु संघटनेषु च नवनियुक्तेभ्यः 51,000 युवभ्यः नियुक्तिपत्राणि प्रदद्यात्। अत्रावसरे प्रधानमंत्री नियुक्तान् जनान् अपि सम्बोधयेत्। वृत्त्यवसरमेलकः एषः वृत्त्यवसरसर्जनाय प्रधानमन्त्रिणः प्रतिबद्धतायाः दिशि एकः महत्वपूर्णः पदक्षेपः अस्ति। पदक्रमेण एतेन अशेषे हि देशे अधुना यावत् 10,00,000 नियुक्तिपत्राणि प्रदत्तानि। एते नियुक्तयः कर्मचारिणः रेलमन्त्रालय, गृहमन्त्रालय, प्रैषविभाग, स्वास्थ्य परिवार कल्याण मन्त्रालय, वित्तीय सेवा विभागेषु कार्यरताः भविष्यन्ति। केन्द्रीय गृहमन्त्री अमित शाहः अद्य केरलयात्रायां गच्छति। अत्रान्तरे असौ महत्वपूर्ण राजनीतिक सांस्कृतिक कार्यक्रमेषु सहभागितां कुर्यात्। एतदनु अनेकैः कार्यक्रमैः सममेव गृहमन्त्री अद्य राज्ये भाजपेति कार्यालयस्य उद्घाटनमपि कुर्यात्। अत्र कार्यक्रमे भाजपा इत्येतस्य वरिष्ठाः नेतारः अथ कार्यकर्तारः सम्मिलिताः भवेयुः। भारतस्य मराठा सैन्य परिदृश्यं यूनेस्को इत्यनेन संस्थानेन विश्वरिक्तसूच्यां समावेशितम्। एतां सूचनां विदेशमन्त्री डॉक्टर एस जयशंकरः सामाजिके सञ्जालपटले एक्स इत्यत्र प्रकाशितवान्। विदेशमन्त्री लिखितवान् यत् अहं प्रसन्नः अस्मि यत् भारतस्य मराठा सैन्य परिदृश्यं यूनेस्को इत्येतस्य विश्वरिक्तसूच्यां सम्मेलनं सञ्जातम्। 17-19 शताब्द्योः मध्ये विकसिताः एताः असाधारण दुर्गबन्धाः प्रणालयः मराठा रक्षा प्रणालीनां जटिलता रणनीतिककौशलेन समं समृद्धसभ्यागतरिक्थम् अपि द्योतयन्ति। अहमदाबाद नगरे जाताम् एयर इंडिया इति समवायस्य विमानदुर्घटनाम् आलक्ष्य अन्वीक्षणसमितिः स्वीयं प्रारम्भिकप्रतिवेदनं प्रकाशितवती। प्रतिवेदने अनेकानि तथ्यानि समक्षं समायातानि। प्रतिवेदने लिखितमस्ति यत् दुर्घटनायाः बृहत्तमं कारणं विमानस्य उभयोः सञ्चालितेन्धनकोशयोः इन्धनापूर्तौ अवरोधनम् आसीत्। एतस्मात् कारणात् एव उड्डयनसमये विमानं दुर्घटनाग्रस्तं जातम् इति। एकं राष्ट्रम् एकं निर्वाचनम् इत्येतस्मै प्रकल्पाय 29-तमे संशोधनाधिनियमे संयुक्तसंसदीयसमितेः उपवेशनं संसदि समायोजितम्। एतस्मिन् उपवेशने सर्वोच्चन्यायालयस्य द्वौ पूर्वमुख्यन्यायाधीशौ न्यायमूर्तिनौ DY चन्द्रचूड JS खेहरौ समितेः समक्षम् अनेकान् परामर्शान् उपस्थापितवन्तौ। ध्येयं यत् साम्प्रतं यावत् अस्याः संयुक्तसमितेः 4 उपवेशनानि समनुष्ठितं गतानि। रक्षामन्त्रालये गतदिने NCC अर्थात् राष्ट्रीय कैडेट कोर इत्येतस्य पूर्व कैडेट इति संघस्य शासनिकपरिषदः प्रथमा मन्त्रणा आयोजिता। एतस्मिन् उपवेशने रक्षामन्त्री राजनाथ सिंहः अध्यक्षत्वेन उपस्थितः। तत्रैव विशेषतः अत्र उपवेशने सांसदः मनोज तिवारी, रक्षा सचिवः राजेश कुमार सिंहः, शिक्षा सचिवः संजय कुमारः, युव प्रकरणानां सचिवपदासीना डॉक्टर पल्लवी जैन गोविलः अथ NCC इत्येतस्य महानिदेशकः लेफ्टिनेंट जनरल पदासीनः गुरबीर सिंह पाल सिंहः उपस्थिताः अभवन्। एतस्मिन् उपवेशने राष्ट्रनिर्माणे NCC इत्येतस्य पूर्व कैडेट इत्येतेषां भूमिकाविषये अपि चर्चा जाता। ध्येयं यत् प्रधानमन्त्री नरेंद्र मोदी अपि NCC इत्येतस्य पूर्व कैडेट इत्येतस्य संघस्य प्रथमः सदस्यः अस्ति। राष्ट्रीय सुरक्षा परामर्शदः अजीत डोभाल इत्येषः चेन्नई नगरस्थितस्य IIT मद्रास इत्याख्यस्य संस्थानस्य 62तमे दीक्षांत समारोहे सम्मिलितः अभवत्। अत्रावसरे असौ ऑपरेशन सिंदूर इत्याख्ये विशेषाभियाने भारतीय सैनिकैः कृतस्य वीरतापूर्वकस्य कार्याचरणस्य प्रशंसां कृतवान्। असौ अग्रे कथितवान् यत् एतस्मिन् अभियानावधौ स्वदेशे निर्मितानां शस्त्राणां प्रयोगेण एव आतङ्किस्थलानि विनष्टानि जातानि इति। अजीत डोभालः ऑपरेशन सिंदूर इत्येतम् अभियानं सफलम् उक्तवान्। असौ अवदत् यत् भारतीय सैनिकैः पाकिस्तान देशस्य 9 आतङ्किस्थलानि ध्वस्तानि। अस्मै कार्याचरणाय केवलं 23 निमेषाः एव प्रयुक्ताः अभवन्।
we decided to have 9 terrorist targets in the crisscross of Pakistan. It was not only border area something, which we thought were there different. We missed none. We hit nowhere else except that. And it is also not that this was a very, it was precise to the point where we knew who is where. Entire operation was started at 5 minutes past 1 and was over at 28 minutes past 1. केन्द्रीय विश्वविद्यालयानां कुलपतीनां द्विदिवसीयं सम्मेलनं गुजरात राज्यस्य केवडिया स्थले केन्द्रीय मन्त्रिणः धर्मेन्द्र प्रधान वर्यस्य अथ राज्यमन्त्रिणः सुकान्तो मजुमदारस्य उपस्थित्यां समायोज्यमानः अस्ति। एतस्मिन् सम्मेलने देशस्य 50 विश्वविद्यालयानां कुलपतयः सहभागितां समाचरन्ति। सम्मेलनस्य मुख्यः विषयः NEP 2020 इत्येतस्याः राष्ट्रियशिक्षानीतेः कार्यान्वयनस्य समीक्षा मूल्यांकनं योजनायाः माध्यमेन विकसित भारत 2047 इत्येतस्य संकल्पस्य साक्षात्करणम् अस्ति। एतस्मिन् सम्मेलने चिन्तन शिविरे दिल्ली विश्वविद्यालय, हरियाणा, असम, राजस्थान केन्द्रीय विश्वविद्यालय, कश्मीर केन्द्रीय विश्वविद्यालय, राष्ट्रीय संस्कृत विश्वविद्यालय, सिक्किम, त्रिपुरा, जवाहरलाल नेहरू, इलाहाबाद विश्वविद्यालयान् समेत्य अनेकानि संस्थानानि सहभागितां समाचरन्ति। अत्रान्तरे केन्द्रीय मन्त्री सुकान्तो मजुमदारः कथितवान् यत् प्रधानमन्त्रिणः मोदिनः नेतृत्वे देशस्य सर्वे एव केन्द्रीय विश्वविद्यालयाः समन्वयपुरस्सरं कार्यं कुर्वन्ति। विश्वविद्यालय अपने एक दूसरे के साथ कोऑर्डिनेशन से काम करें और NEP 2020 जो है, जो हमारा मसौदा है जिसको आगे लेकर हम सामने चल रहे हैं आदरणीय प्रधानमंत्री जी के नरेंद्र भाई मोदी जी के नेतृत्व में और हमारे शिक्षा मंत्री माननीय धर्मेंद्र प्रधान जी की मार्गदर्शन में, तो इसको धरातल पे लाने का काम कैसे हो सकता है, इस पे ऊपर टॉक हो रहे हैं। तावत् सम्मेलनस्य आयोजकः वडोदरा केन्द्रीय विश्वविद्यालयस्य कुलपतिः रमाशंकर दुबे इत्येषः कथितवान् यत् एतस्मिन् सम्मेलने राष्ट्रियशिक्षानीतेः 2020 इत्येतस्याः प्रगतेः समीक्षा अथ भविष्यगतं प्रारूपम् आलक्ष्य चर्चा समाचरिता। इस कॉन्फ्रेंस का उद्देश्य था कि राष्ट्रीय शिक्षा नीति 2020 की जो घोषणा की गई है उसमें कितना इम्प्लीमेंट हो चुका है और आगे का हमारा रोड मैप क्या है। जैसे राष्ट्रीय शिक्षा नीति 2020 ये पहली ऐसी नीति है जो कि भारतीयता की बात करती है, भारतीय ज्ञान परंपरा की बात करती है और स्किल वाले युवाओं को तैयार करने की बात करती है। तो इस पर मंथन होगा कि हमारे देश की क्या क्या भविष्य की आवश्यकताएं हैं और किस प्रकार हम अपने पाठ्यक्रम में हम सुधार करें ताकि जरूरत के मुताबिक, समाज की जरूरत के मुताबिक, इंडस्ट्री की जरूरत के मुताबिक हम युवाओं को, कौशल युक्त युवाओं को हम विश्वविद्यालयों से अपने पैदा कर सकें। मलेशिया देशस्य राजधान्यां कुआलालम्पुरे आयोजितस्य 15 पूर्ववर्त्यैष्या शिखरसम्मेलनस्य विदेशमन्त्रिणाम् उपवेशनात् भिन्नं भारतस्य विदेशराज्यमन्त्रिपदासीना पवित्रा मार्गरेटा इत्यसौ संयुक्तराज्य अमेरिकादेशस्य विदेशमन्त्रिणा मार्को रूबियो इत्यनया समं मेलनं कृतवान्। अत्रावधौ उभौ नेतारौ पारस्परिकसहयोगेषु अथ क्षेत्रीयप्रसङ्गेषु चर्चां कृतवन्तौ। DD न्यूज़ इत्येषा हि वाहिनी तादृशी अन्यतमा वाहिनी अस्ति या संस्कृतभाषायां वार्ताः संस्कृतकार्यक्रमं च प्रसारयति। लोकप्रसारकत्वेन विद्यमानायाः प्रसारभारत्याः अन्तर्गतं DD न्यूज़ वाहिन्यां संस्कृतभाषिकः प्रसिद्धः वार्तावली इत्याख्यः साप्ताहिकः कार्यक्रमः प्रसार्यते। हर्षविषयः एषः यत् एतस्य वार्तावलीति कार्यक्रमस्य 500तमः अङ्कः अद्य प्रसारितः भवेत्। वार्तावली तादृशः कार्यक्रमः अस्ति यः आबालवृद्धेभ्यः रोचते। कार्यक्रमे केन्द्रजत्रिज्या व्यासपरिधि इत्येतेषु प्रभागेषु संस्कृत संस्कृति संस्कार मनोरञ्जनादिकं सर्वमपि समन्वितं भवति। एतस्य हि कार्यक्रमस्य प्रथमः अङ्कः 10 वर्षेभ्यः पूर्वं 15/2000 जून् मासस्य 28 दिनाङ्के प्रसारितः आसीत्। तस्मिन्नेव दिने थाईलैंड देशस्य राजधान्यां बैंकॉक नगरे 16 विश्वसंस्कृतसम्मेलनस्य उद्घाटनमपि जातमासीत्। संस्कृतकार्यक्रमे एतस्मिन् सुभाषितं, प्रवाहिवार्ताः, संस्कृतसंस्कृत्याधृतं वृत्तं,
त्रिज्या प्रभागे केनचित् प्रसिद्ध विदुषा सह संवादः, संस्कृतसङ्गीतनिर्झरी इत्येते अंशाः प्रकाश्यन्ते। एषः तादृशः कार्यक्रमः अस्ति यस्मै मान्यजनाः स्वप्रेम यथाकालं प्रदर्शयन्ति। मित्राणि निवेद्यन्ते तत्र भवन्तः यत् वार्तावली कार्यक्रमस्य अतिविशिष्टस्य 500तमाङ्कस्य प्रसारणम् अद्य सायं 6:30 अवश्यम् अवलोकयन्तु। तदन्तर्गतं निर्मितम् एतत् प्रचारचलचित्रम् अवलोकयन्तु। दूरदर्शन न्यूज का गौरवशाली कार्यक्रम वार्तावली अब पूरे कर रहा है अपने 500 ऐतिहासिक एपिसोड्स। 10 वर्षों की निरंतर साधना, एक भाषा जो हमारी परंपरा भी है और भविष्य भी। संस्कृत में समाचार, संवाद और समर्पण की अनूठी मिसाल। संस्कृत जगत को विशेष समर्पण। साक्षी बनिए इस ऐतिहासिक क्षण का। देखिए वार्तावली का विशेष कार्यक्रम इस शनिवार शाम 6:30 बजे सिर्फ डीडी न्यूज पर। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।